व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य व्याख्यानं प्रचलति। अद्य अतिशायने तमविष्ठनौ इति सूत्रस्य व्याख्यानं जायमानं विद्यते। अतिशायने तमविष्ठनौ इति सूत्रविषये काशिकाकारेण किं प्रतिपादितम् इति तावत्पूर्वं विचार्यते। काशिकाकारः कथयति यत् अतिशयनम् प्रकर्षः, अतिशयनमेव अतिशायनम्, तस्य अर्थः भवति प्रकर्षः, अर्थात् प्रकर्षे वाच्ये। अत्र अतिशयनम् इति वक्तव्य, अतिशयनम् इति कथम् इति जिज्ञासायां काशिकाकारः प्रतिपादयति। निपातनात् दीर्घत्वम्, अत्र निपातनात् दीर्घः संजातः। इदम् अतिशायनम् इति पदं प्रकृत्यर्थ विशेषणं वर्तते। प्रकृत्यर्थ विशेषणं चैतत् इति काशिकाकारः लिखति। फलतः अतिशयन विशिष्टेर्थे वर्तमानात् प्रातिपदिकात् स्वार्थे तम प्रत्ययः इष्ठन् इति प्रत्ययश्च भवतः। प्रकृति विशेषणं च स्वार्थिकानां द्योत्यं भवति। यतोहि अत्र प्रश्नः भवति यत् यदा अतिशायने इति अर्थः अत्र कथितः वर्तते, कथम् अत्र स्वार्थे प्रत्ययः? अत्र अतिशायने अर्थे प्रत्ययः भवति। तदा उच्यते अतिशायने अर्थे प्रकृतिः विद्यमाना वर्तते। अतः अत्र प्रकृत्यर्थः अतिशायनः, तत्र तम अर्थम द्योतयति अयं प्रत्ययः। अतएव अत्र काशिकाकारः प्रतिपादयति प्रकृत्यर्थ विशेषणं तो स्वार्थिकानां द्योत्यं भवति। स्वार्थिकानां द्योत्यं प्रकृत्यर्थ विशेषणं भवति। सर्वे इमे आढ्याः, तो एवं येषाम् अतिशयेन आढ्यः आढ्यतमः, दर्शनीयतमः, सुकुमारतमः एवं अर्थः भवति। तो अत्र अतिशयेन आढ्य इति अर्थः आढ्य शब्दस्य वर्तते, किन्तु अयम् आढ्य शब्दः अत्र स्वयमेव अतिशयार्थस्य कथनस्य तत्र तदर्थं न कथयति सामान्यरूपेण, यावत् तत्र तमादिप्रत्ययः न भवन्ति इति कृत्वा एते तमवादिप्रत्ययाः अत्र एतस्य अर्थस्य द्योतकाः भवन्ति इति कृत्वा अत्र प्रकृत्यर्थः एव अत्र स्वार्थः अत्र विवक्षितः। अतएव अत्र कथयति येषाम् अतिशयेन आढ्याढ्यतमः, अर्थात् प्रकृत्यर्थ विशेषणं च स्वार्थिकानां द्योत्यम् अत्र वर्तते। फलतः अतिशयेन आढ्याढ्यतमः, अतिशयेन दर्शनीयः दर्शनीयतमः, अतिशयेन सुकुमारः सुकुमारतमः, एवं सर्वे इमे पटवः। अयम् येषाम् अतिशयेन पटुः पटिष्ठः, अतिशयेन लघु लघिष्ठः, अतिशयेन तत्र
स्थिरः इति गरिष्ठः एव रूपेण अतिशयेन गुरुः इति गरिष्ठः एवं क्षमताम् अतिशयेन गुरुः गरिष्ठः अत्र गुरु इत्यस्थाने गरु इति आदेशः भवति फलतः अत्र पटिष्ठः लघिष्ठः गरिष्ठः यदा च प्रकर्षवतां पुनः प्रकर्षः विवक्षते तदा अतिशायिकान्तात् अपरः प्रत्ययः भवत्येव यदा अत्र प्रकर्षवतां पुनः प्रकर्षः विवक्षते अनेके प्रकर्षवन्तः सन्ति तेषु कश्चन एकः प्रकृष्टः वर्तते तदर्थमपि अतिशयनार्थं तत्र प्रत्ययः भवति यदा तत्र देवो वा सवितः प्रार्पयति श्रेष्ठतमाय कर्मणे युधिष्ठिरः श्रेष्ठतमः कुरूणाम् एवं रूपेण प्रयोगाः प्राप्नुवन्ति तेन इत्थं भवति अनेकेषु श्रेष्ठेषु यः कश्चन अपरः अतिशयेन श्रेष्ठः वर्तते कृत्वा तत्रापि अन्यः प्रत्ययः भवति एवं अत्र विचारः सञ्जातः अग्रे तावत् एतस्मिन् विषये भाष्यदृष्ट्या वयं विचारं कुर्मः एतत् सूत्रस्य विषये भाष्यकारः अत्र सम्यक्तया विचारयति पूर्वम् अयं विचारः आयाति अतिशायन इत्युच्यते किम् इदम् अतिशायनः इति अतिशायन पदार्थः कः भाष्यकारः कथयति देश्याः सूत्रनिबन्धाः क्रियन्ते यावत् ब्रूयात् प्रकर्षे अतिशयः इति तावत् अतिशायन इति किं तात्पर्यम् एतस्य देश्यानां साधुत्वेन प्रतिपाद्याः शब्दाः देशाः देष्टव्याः अर्थात् साधुत्वेन प्रतिपाद्याः एते शब्दाः सूत्रनिबन्धाः क्रियन्ते अर्थात् सूत्रे निबध्यन्ते प्रसंगेन साधुत्व प्रतिपादनार्थम् अतः अत्र निपातनात् दीर्घत्वम् अनेन सिद्ध्यति यावत् ब्रूयात् प्रकर्षे अतिशयः इति तावत् अतिशायनः इति भाष्यकारः लिखति एतस्य किं तात्पर्यम् अत्र यावत् एवं उक्तं वर्तते अतः तावत् यावत् ब्रूयात् प्रकर्षे अतिशयः तावत् अतिशायनः अर्थात् यावत् प्रकर्षः कथ्यते तावदेव अतिशायनस्य द्योतता वर्तते अत्र यावत् तावत् शब्दौ परिमाणोपाधिकौ अपि वर्तेते परिच्छेद तत्र साधर्म्यात् अन्यत्रापि एते पदे प्रयुज्येते प्रकर्षः अत्र कीदृशः अत्र कैयटः कथयति अनेकार्थत्वात् धातूनाम् अत्र शेतिः अभिभवे अतिशब्दस्ति द्योतकः तस्यैव अर्थस्य यद्यपि शीङ् धातुः स्वापे अर्थे प्रयुज्यते किन्तु धातूनाम् अनेकार्थत्वात् अत्र शीङ् धातुः अभिभव अर्थेपि प्रयुज्यते अतिशब्दः अत्र द्योतकत्वेन वर्तते यथा तिष्ठतिर्गतिनिवृत्तौ वर्तते सैव गतौ अपि वर्तते प्रशब्दस्तत् गतस्य प्रारंभस्य द्योतकः भवति यथा प्रतिष्ठते इति एवं रूपेण प्रयोगः भवति एवमेव अत्रापि विचारणीयमस्ति अग्रे तावत् भाष्यकारः पुनः अत्र विचारयति कस्य पुनः प्रकर्षे प्रत्ययः उत्पद्यते अत्र प्रकर्षः यः विवक्षितः तर्हि कस्य प्रकर्षः विवक्षितः भवति यस्मिन् अर्थे प्रत्ययः कथ्यते उच्यते ज्ञाप्रातिपदिकात् इति वर्तते ज्ञाप्रातिपदिकस्य प्रकर्षे अत्र सूत्रेषु एते सूत्रेषु चतुर्थपञ्चमाध्यायस्थेषु तत्र तावत् ज्ञाप्रातिपदिकात् इति सूत्रस्य अनुवृत्तिः सर्वभवति अधिकारत्वात् ज्ञाप्रातिपदिकात् इति सूत्रं चतुर्थाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं वर्तते तस्य अधिकारः पञ्चमाध्याय परिसमाप्तिपर्यन्तं वर्तते तेन सर्वेपि
प्रत्ययाः यन्तात् तावन्तात् प्रातिपदिकाच्च भवन्ति। अतः अत्र प्रकर्षः कस्य विवक्षितः स्यात्? ज्ञाप् प्रातिपदिकस्य प्रकर्षः विवक्षितः भवति। तेन ज्ञाप् प्रातिपदिकस्य प्रकर्षे अत्र तम प्रत्ययः इष्ठन् प्रत्ययः हेतु भवतः। ज्ञाप् प्रातिपदिकं वै शब्दः न च शब्दस्य प्रकर्षौ स्तः। ज्ञाप् प्रातिपदिकम् इति शब्दः वर्तते। तो शब्दस्य न च प्रकर्षः भवति न च अपकर्षः भवति। द्रव्यादेशः तत्र प्रकर्षापकर्षौ भवतः न तु कस्यचित् शब्दस्य। उच्यते शब्दे असंभवात् अर्थे कार्यं विज्ञास्यते। अर्थात यह शब्दः अत्र उच्चरितः भवति प्रकर्ष कथनाय। तो यम यस्य अर्थस्य वाचकः शब्दः स प्रकर्षस्य वाचकः भवति। अतः अत्र शब्दे असंभवात् अर्थे कार्य विज्ञास्यते। प्रकर्षस्य संबंधः शब्देन भवितुमर्हति इति कृत्वा अर्थे कार्यं विज्ञास्यते। अर्थात यस्य अर्थस्य वाचकः स शब्दः तस्य प्रकर्षे सति अत्र तम प्रत्ययः इष्टन् प्रत्ययः इति हेतु प्रत्ययो भवतः। एवं अत्र ज्ञाप् प्रातिपदिकात् इति प्रतीकमादाय कैयटः अत्र सम्यक् व्याख्यानं करोति। स कथयति ननु सुबन्त समानाधिकरण वृत्तिभिः एतैः तद्धितैः भवितव्यम्। यतो सुबन्तात् तद्धितोत्पत्ति इत्यपि सिद्धान्तः वर्तते। तो सुबन्त समानाधिकरण वृत्तिभिः एतैः तद्धितैः भवितव्यम् यथा अन्यत्र उक्तं वर्तते भाष्यादिषु। प्रियकुशनादिषु पुनः प्रवर्तते असौ विभक्त्यन्तः। घकालतरेषु कालनाम इति अलुग् विधानात् लिंगाच्च घकालतरेतर तत्र अलुग् विधानात् इति ज्ञायते। उच्यते अयं दोषः नास्ति नैष दोषः प्रकृतेः इदम् उपलक्षणम्। इदं प्रकृतेः उपलक्षणं वर्तते। तेन किं भवति? तत्र प्रकृति का तो सा च प्रकृति सुबन्ता वा भवतु ज्ञाप् प्रातिपदिकं वा। तो सा प्रकृति सुबन्ता वा भवतु ज्ञाप् प्रातिपदिक लक्षण वा भवतु। अतः तत्र विशेषे तात्पर्यं नास्ति। फलतः अत्र ज्ञाप् प्रातिपदिकात् इत्यस्य भी संबंधः भवति। कदाचित् सुबन्तात् तद्धितोत्पत्तिः इति यदा ज्ञायते तदा सुबन्तः सुबन्तापि प्रकृतिः भवति। एवम् अत्र विज्ञापितम्। अत्र कैयटः न च शब्दस्य प्रकर्षापकर्षौ स्तः इति प्रतीकमादाय वदति। शब्दस्य अभिधानत्वात् अभिधानस्य च अभिधेये गुणभावात् गुणस्य च सोपकारं प्रत्यनपेक्षत्वात् इति भावः। शब्दस्य अभिधानत्वात् शब्दः किं करोति? कस्यापि अर्थस्य अभिधानं करोति। अभिधानस्य अभिधेये गुणभावात् यत् अभिधानं वर्तते तत् अभिधेये या तस्य अभिधेयः भवति तत्र गुणभावेन प्रवर्तते। गुणभावेन इत्युक्ते अप्रधानभावेन। गुणस्य च सोपकारं प्रत्यक्षानपेक्षत्वात्। गुणस्य सोपकारं प्रति
अपेक्षा न भवति इत्यर्थः। यदा तु तस्य गुणभावः नास्ति तदा भवत्येव प्रकर्षयोगः। यदा गुणभावः अप्रधानभावः, यदा गुणभावः अप्रधानभावः नास्ति तदा तत्र प्रकर्षयोगः भवति। यथा उच्च इति शब्दः वर्तते, उच्च इति शब्दः उच्चगुणस्य वाचकः भवति, किन्तु कुत्रापि सः यदा गुणं न कथयति, द्रव्यं कथयति, तदा तत्र प्रकर्षस्य सम्बन्धः भवितुम् अर्हति। यथा उच्चतरः शब्दः नीचतरः शब्दः इति भवति एव रूपेण। न च यथा शुक्लतरः पटः इति गुणस्य अभिधानं भवति। अत्रापि प्रकर्षः अङ्गीक्रियते द्रव्यप्रकर्षहेतुत्वेन तथा शब्दस्यापि आश्रियताम्। यथा अत्र प्रकर्षः अङ्गीक्रियते द्रव्यप्रकर्षहेतुत्वेन तथा शब्दस्यापि द्रव्यप्रकर्षहेतुत्वेन अत्र स्वीक्रियताम्। कथम् अत्र सर्वत्र अतिशयादीनां सम्बन्धः नैव मन्यते। अत्र प्रतिपादयति कैयटः, शुक्लादयः द्रव्यसमवेताः स्वयं प्रकृष्टाः द्रव्यप्रकर्षहेतवः भवन्ति इति युक्तः तत्र गुणप्रकर्षाश्रयः। तात्पर्यं किमस्ति? अत्र एवम् उच्यते, शुक्लादयः शब्दाः गुणवाचकाः सन्ति, ते द्रव्यसंवेताः द्रव्यसमवायसम्बन्धेन वर्तन्ते। गुणगुणिनोः समवायसम्बन्धस्य सत्त्वात्। स्वयं प्रकृष्टाः द्रव्यप्रकर्षहेतवः भवन्ति। यदा ते स्वयं प्रकृष्टाः तर्हि द्रव्यप्रकर्षस्य हेतवः भवन्ति इति युक्तः तत्र गुणप्रकर्षाश्रयः। शब्दः किं करोति? तो शब्दस्तु वाचकत्वात् अविधेया समवायात् सः वाचकः भवति, अतः अविधेये समवायसम्बन्धेन न वर्तते। तो स्वगतेन प्रकर्षेण अविधेयं प्रकर्षयुक्तं न शक्तः अवगमयितुम्। स्वगतेन प्रकर्षेण अविधेयं प्रकर्षयुक्तं न शक्तः अवगमयितुम् इति तात्पर्यं तत्र तस्य सिद्ध्यति। तो इत्थम् अत्र कैयटः एतस्य भाष्यग्रन्थस्य विचारं विदधाति। अत्र प्रश्नः पुनः प्रवर्तते, भवान् कथयति ज्ञाप्रातिपदिकात् इत्यस्य अधिकारः वर्तते, तर्हि ज्ञाप्रातिपदिकार्थः पुनः कः? अर्थात् द्रव्यं, गुणः, कर्म, सामान्य, विशेष इत्यादिषु कस्मिन् स्वरूपे तस्य स्थितिः वर्तते इति प्रश्नः भवति। कः पुनः ज्ञाप्रातिपदिकार्थः? चेदुच्यते द्रव्यम् इति। तो न वै द्रव्यस्य प्रकर्षः इष्यते, द्रव्यस्य प्रकर्षः न इष्यते अत्र। एवं तर्हि गुणः, गुणस्य प्रकर्षः भवतु नाम। अत्र विषये द्रव्यं किमस्ति वा, गुणः किमस्ति वा इति विषये कैयटः सम्यक् विचारयति। नागेशभट्टोऽपि अत्र स्वीयं विचारं प्रस्तौति। अनयोः विचारः अत्र द्रष्टव्यः अस्माभिः। यदुच्यते अत्र कः पुनः ज्ञाप्रातिपदिकार्थः द्रव्यम् इति यत् कथितं वर्तते, तत्र द्रव्यम् इति प्रतीकम् आदाय अत्र कैयटः कथयति, यत् किञ्चित् इदं तत् इति सर्वनाम परामर्शयोग्यं वस्तु तद्द्रव्यत्वेन विवक्षितम्। अर्थात् यत् किञ्चित् इदम् इति यत् वाक्यं वर्तते, तत्र तत् इति सर्वनाम परामर्शयोग्यं यत् किमपि वस्तु वर्तते, तद् वस्तु किं भवितुम् अर्हति? अत्र द्रव्यं विना यशासार दिव्यमेव भवितुम् अर्हति। द्रव्यं नाम किम्? तो जातिगुण क्रियाश्रयत्वं द्रव्यत्वम्।
यस्य आश्रयः जातेः आश्रयः गुणस्य आश्रयः क्रिया आश्रयः वर्तते सः पदार्थः द्रव्यम्। यथा अत्र घटः भवति तत्र घटत्व जातिः वर्तते। नीलो घटः रक्तो घटः एव रूपेण तत्र रक्तादि गुणाः वर्तन्ते। एवं अत्र क्रियापि काचन भवति। घटम् आनयति, घटः तिष्ठति, घटेन जलम् आहरति इत्यादिषु तत्र क्रियायाः सम्बन्धः वर्तते। तो एवं जातिगुण क्रिया अपि गृह्यन्ते तस्य तात्पर्यं भवति। न वै द्रव्य प्रकर्षः इष्यते। यद् वस्तु स्वातन्त्र्येण अवधीयते तस्य प्रकर्षः नास्ति। यथा अत्र शुक्लतरं रूपम्। अत्र गुणस्यापि प्राधान्येन आश्रयात् द्रव्याश्रितादेव निमन्तरात् तात प्रकर्षः। द्रव्यस्य आश्रितात् एव अत्र प्रकर्षः भवति। कथमिति? निमित्तान्तरात् प्रकर्षः। कस्यचित् अन्यचित् शीत्वमादाय अत्र विचारः करणीयः। इत्थमत्र प्रस्तुतवान्। कैयटः यद्वस्तु स्वातन्त्र्येण विधीयते तस्य प्रकर्षः नास्ति तथा हि शुक्लतरं रूपम् इत्यत्र गुणस्य प्राधान्येन आश्रयणात् द्रव्याश्रितत्वादेव निमित्तरान्तात् प्रकर्षः मान्यः भवति। अग्रे तावत् यः भाष्यग्रन्थः वर्तते इदं तर्हि गुणः। एतस्य किं तात्पर्यम्? एवं तर्हि अत्र एतद् विषये कैयटः कथयति आश्रितः अविधेयधर्मः गुणः। कः आश्रितः वर्तते? अविधेयधर्मः गुणः आश्रितः भवति। अत्र सः कश्चित् एवं सः कश्चित् शब्द प्रवृत्ति निमित्तं वर्तते। यस्य तत्र शब्देन तस्य ज्ञानं भवति इत्यर्थः। तद्द्रव्यत्वेन विवक्षितं तेन जातिगुणक्रिया अपि गृह्यन्ते। अत्र उच्यते यत् आश्रितः अविधेयधर्मः गुणः स कच्चित् शब्दप्रवृत्तिनिमित्तं शुक्लतरः पटः इति। यथा पटस्य स्वतो न शुक्लस्य नाप्यशुक्लस्य शुक्लो गुणः व्यपदेशे हेतुः एवं स्वगतप्रकर्षद्वारेणैव द्रव्यस्य स्वतोपकृष्टस्य प्रकृष्टव्यपदेश हेतुर्भवति। किं तात्पर्यम् एतस्य? यः अविधेयधर्मः गुणः आश्रितः भवति सः कश्चित् शब्दप्रवृत्तिनिमित्तत्वेन वस्त्रं गृह्यते। कदाचित् शुक्लतरः पटः इति। अत्र किं भवति? अत्र शुक्लतरं रूपम् इत्यत्र यत् स्वरूपम् अत्र प्रदर्शितं तदेव अत्र शुक्लतरः पटः इति यः प्रयोगः भवति। अत्र पटस्य स्वतः न शुक्लस्य नापि शुक्लस्य शुक्लः मृगः वर्तते। अग्रे तावत् तत्र विचारः भवति यत् पटस्य स्वतः न शुक्लस्य नापि अशुक्लस्य शुक्लः गुणः व्यवदेशे हेतुः। एवं अग्रे तत्र उच्यते यत् पटस्य स्वतो न शुक्लस्य नापि अशुक्लस्य शुक्लः गुणः व्यपदेशे व्यवदेशनां व्यवहारे हेतुः
एवं स्वगत प्रकर्षद्वारेण द्रव्यस्य स्वतः अपकृष्टस्य प्रकृष्ट व्यपदेश हेतुर्भवति। यदा अत्र संस्कारः भवति तदा अपकृष्टस्य प्रकृष्ट व्यपदेश हेतुता सिद्ध्यति। यदा अत्र भर्तृहरि कथनमपि अत्र उपन्यस्तं कैयटेन द्रव्यस्य अव्यपदेशस्य य उपादीयते गुणः। अव्यपदेशस्य अर्थात यस्य व्यपदेशः प्राधान्यत्वेन उल्लेखः विशेषत्वेन उल्लेखः द्रव्यस्य तत्र नास्ति, यह गुणः सः उपादीयते, यः गुणः तस्य उपादीयते गृह्यते। तत्र व्यपदेशाय भवति। तत्र किमर्थं भवति? व्यपदेशाय भेदका भवति। किमर्थं? व्यपदेशाय व्यवहाराय तत्प्रकर्षः विधीयते। तस्य प्रकर्षः अत्र कथ्यते। अरूपं पररूपेण द्रव्यम् आश्रयते यथा। यदा अरूपं द्रव्यं पररूपेण एवं एतस्य स्वरूपं वर्तते। द्रव्यस्य अव्यपदेशश्च यः गुणः उपादीयते भेदको व्यपदेशाय। तो तत्र भेदकः व्यपदेशाय व्यवहाराय भवति, मुख्य व्यवहाराय भवति। विशिष्टावदेशा व्यवदेशा मुख्य व्यवहारः। तत्प्रकर्षः अभिधीयते। तत्प्रकर्षात् तवा तत्र कथ्यते। अरूपं पररूपेण द्रव्यम् आख्यायते यथा। यथा अरूपं द्रव्यं पररूपेण व्याख्यायते। एवं अप्रकर्षं प्रकर्षं वा इत्थम् एतस्य तत्र कथनीयं वर्तते। अरूपं पररूपेण द्रव्यम् आख्यायते यथा। यथा अरूपं द्रव्यं पररूपेण आख्यायते। अरूपं द्रव्यम् अर्थात अदृश्यं यत् अदृश्य रूपं यद् द्रव्यं तत् यथा आख्यायते यथा कथ्यते। अप्रकर्षं प्रकर्षेण गुणस्य अप्रकर्षं प्रकर्षेणापि इष्यते। एवमपि अत्र भवति। अर्थात गुणस्यापि अप्रकर्षणं प्रकर्षेण गुणस्य यत् अप्रकर्षणं वर्तते, प्रकर्षणं प्रकृष्टता यन्नास्ति तदपि अत्र प्रकर्षं तस्य उच्यते कथ्यते। सत्त्वस्यैव प्रधानस्य न विना भेद हेतुना प्रकर्षो विद्यते नापि शब्दस्योपैति वाच्यता। तो सत्त्वस्यैव प्रधानस्य भेद हेतुना विना न प्रकर्षः विद्यते। सत्प्रधानस्य सत्त्वस्य सत्प्रधानस्य सत्त्वस्यैव भेद हेतुना विना भेद हेतुरूपेण तत्र संबध्यते। एवं रूपेण अत्र कैयटः अत्र प्रतिपादयति। तत्र वास्तवः प्रकर्षः द्रव्ये भवतु मा वा, अर्थात वास्तवः यः प्रकर्षः सद्रव्ये भवतु मा वा भवतु। आश्रित धर्मद्वारकस्तु तत्प्रकर्षः शब्देन अभिधीयते। आश्रित धर्मद्वारकस्तु तत्प्रकर्षः। तत्प्रकर्षः आश्रित धर्मद्वार इव तत्र प्रकर्षः। तो एवं अग्रे उच्यते। अद्रव्य प्रकर्षे इति निषेधः उपचरित गुणक्रियागत प्रकर्ष द्रव्य विषयो द्रष्टव्यः। अद्रव्य प्रकर्ष यदा अद्रव्य प्रकर्षः उच्यते अद्रव्य प्रकर्षे इति निषेधेन उपचरित गुण क्रियाकारक भाव तो एवं अत्र अद्रव्य प्रकर्षे इति निषेधः उपचरित गुण क्रियागत प्रकर्ष द्रव्य विषयः अत्र करणीयः भवति। एवं अत्र उच्यते
अव्यवदेशे यथा पूर्वमस्माभियुक्तं धर्मयोगमन्तरः स्वरूपेण अव्यवहार्यस्य व्यवदेशी शब्द यथा उच्यते तत्र व्यवहारस्य वाचकः व्यवदेशः इत्यस्य तात्पर्यः भवति व्यवहाराय। तो व्यवहाराय यः भेदकः गुणः उपादीयते तत्प्रकर्षः यः भवति तत्र विषये तरवादि प्रत्ययाः कथ्यन्ते। एवं एतस्य भाष्यस्य ग्रन्थस्य विषये कैयटः अत्र विवेचितवान्, तथैव नागेशभट्टः अपि स्वीयं मतं प्रस्तुतवान्। अत्र अग्रे तावत् भाष्यविचारः भवति एकदेशितया एवमपि गुणग्रहणं कर्तव्यम्। अत्र सूत्रे गुणस्य ग्रहणं करणीयम्। द्रव्यमपि ज्ञाप्रातिपदिकार्थः गुणोऽपि यथा द्रव्यम् अत्र ज्ञन्तम् आवन्तं प्रातिपदिकं च भवति तथैव गुणोऽपि। तो एवं उच्यते अत्र गुणग्रहणमपि कर्तव्यं द्रव्यमपि ज्ञाप्रातिपदिकार्थः गुणेऽपि भवति। तत्र कुत एतद् गुणस्य प्रकर्षे भविष्यति न पुनः द्रव्यस्य प्रकर्षे इति कथनं भवतः किमर्थं वर्तते? यद् गुणस्य प्रकर्षे तु भवति द्रव्यस्य प्रकर्षे न भवति। यथा गुणस्य अत्र नित्यस्य तो एवं अग्रे तावत् उच्यते एवमपि गुणग्रहणं कर्तव्यं द्रव्यमपि ज्ञाप्रातिपदिकार्थः गुणोऽपि। गुणग्रहणमत्र करणीयं। द्रव्यमपि ज्ञाप्रातिपदिकार्थः भवति गुणोऽपि ज्ञाप्रातिपदिकार्थः भवति। प्रश्नः भवति कथम् एवं क्रियते? तेन किम् आयाति? तत्र कुत एतद् गुणस्य प्रकर्षे भवति न पुनः द्रव्यस्य प्रकर्षे। गुणस्य प्रकर्षे भवति द्रव्यस्य प्रकर्षे न भवति इत्यर्थः अपि याति। तस्य वर्णनं कथं भवितुमर्हेत् इति प्रश्नः जागर्ति। अत्र कैयटः कथयति यथा गुणस्य नित्यस्य नित्यद्रव्यसंवेतस्य कस्यचिन् महत्त्वादेः स्वतः प्रकर्षः क्वचित् तादृशसम्बन्धः एव नास्ति। अग्रे तावत् उच्यते क्रियमाणे चापि गुणग्रहणे समान गुणग्रहणं कर्तव्यं शुक्लात् कृष्णे मा भूत्। गुणस्यपि ग्रहणे समान गुणग्रहणम् अत्र करणीयम्। शुक्लात् कृष्णे मा न भवेत् इत्यर्थः। द्वयोः परिपूर्णयोः भिन्नजातीययोः गुणयोः एकस्य परिपूर्णतरत्वे सति प्रकर्षद्भावात् कृष्णावतार। तो अत्र करणीयं किं भवति? उच्यते द्वयोः परिपूर्णयोः भिन्नजातीययोः गुणयोः एकस्य परिपूर्णतरत्वे सति प्रकर्षस्य सद्भावात् अत्र तादृशः सम्बन्धः अत्र क्रियते। तेन किं भवति? शुक्लशब्दात् कृष्णे अर्थे न भवति। शुक्लात् कृष्णे न भवति इत्यर्थः। न तर्हि इदानीम् इदं भवति अध्वर्युवै देवान्। एवं अग्रे उच्यते न तर्हि इदानीम् इदं भवति अध्वर्युर्वै श्रेयान् पापीयान् प्रतिष्ठाता अंधानां कारणतमः। एतेषां स्वरूपस्य स्थितिः कथं भवितुमर्हेत् इति प्रश्नः भाष्यकारेण कथितः वर्तते। न तर्हि इदानीम् इदं भवति अध्वर्युर्वै देयान् श्रेयान् पापीयान् प्रतिष्ठाता अंधानां कारणतमः। अग्रे तावत् उच्यते अध्वर्युवै श्रेयान् अध्वर्युवै पापीयान् अध्वर्युवै प्रतिष्ठाता अध्वर्युवै अध्यानां योगी। तो एवं
उच्यते द्वयोः परिपूर्णयोः भिन्नजातीययोः गुणयोः यदा एकस्य परिपूर्णता अत्र सिद्धा भवति तत्र प्रकर्षेण सद्भावात् कृष्ण शब्दात् शुक्लतर इति शब्दात् वा अत्र तादृशः प्रत्ययः भवति इत्यर्थः। अग्रे तावत् उच्यते भाष्य ग्रंथे नहि तर्हि इदानीमिदं भवति अध्वर्वे श्रेयान् पापीयान् प्रस्थिताः अन्धानां कारणतमः इति। अत्र एतद्विषये एतस्य परिहारत्वेन अत्र कथयति भाष्यकारः समान गुणे एषा स्पर्धा भवति। यदा समान गुणाश्रयता वर्तते अध्वर्युर्वै श्रेयान् अन्येभ्यः प्रशस्येभ्यः इति तात्पर्यं भवति। पापीयान् इत्यस्य प्रतिप्रस्थाता इति अर्थः तत्र भवति इति कथितवन्तः अत्र आचार्यः। अन्येभ्यः प्रशस्येभ्यः अयं विषयः कथितः। पापीयान् अत्र अग्रे उच्यते पापीयान् प्रतिप्रस्थाता अन्येभ्यः पापेभ्यः पापीयान् प्रतिप्रस्थाता भवति। अंधानां कारणतमः इति कणिरियं सौक्ष्मे वर्तते। अंधानां कारणतमः श्रेष्ठः भवति। ये अंधाः वर्तन्ते तेषु कश्चन काणः भवति स श्रेष्ठः भवति। तो सर्वे इमे किंचित पश्यन्ति अयम् एषां काणतमः। येषां काणेषु अयं काणतमः भवति। कश्चित् काचन विशेषता तत्र प्रकटिता भवति। तो अत्र तस्मिन् विषये अत्र उच्यते अंधानां कारणतमः इति कणिः अयं सौक्ष्मे वर्तते। सर्वे इमे किंचित पश्यन्ति अयम् एषां कारणतमः। सर्वे तथा वक्ष्यन्ति। एवं अग्रे उच्यते समान गुणे एषा स्पर्धा भवति आयुर्वैश्रेयान् अन्येभ्यः प्रशस्ये पापीयान् प्रतिस्थाता अन्येभ्यः पापेभ्यः अन्धानां कारणतमः इति कणिरयं सौक्ष्मे वर्तते। सर्वे इमे किंचित पश्यन्ति अयम् एषां कारणतमः इति सर्वे पश्यन्ति। तो इत्थमत्र एतद्विषये उक्तम्। अग्रे तावत् भाष्यकारः कथयति तत्रापि अयं तत्र वचन विशेषोऽपि यः वर्तते सः अत्रत्य एव तत्रोच्यते समान गुणे भिन्नाश्रयवर्तिन् विवक्षिते तदाश्रयः स्पर्धा इत्यर्थः। स्पर्धा पदार्थः कः तद विषय उच्यते। समान गुणे क्रियाश्रयवर्तिन् अर्थात समानः गुणाः सन्ति उभयोः विषये भिन्न आश्रयवर्तिनी। तो अत्र एतद्विषये किं करणीयं भवति तद्विषये उच्यते। कैकेटः अत्र प्रतिपादयति समान गुणे भिन्नाश्रयवर्तिनि विवक्षिते तदाश्रयः अत्र समान गुणः भवति। कणिरयम् एतस्य विषये उच्यते तत्सम्बन्धानापि वास्तवं कारणत्वं विद्यते। तत्सम्बन्धाः एव वर्तन्ते न तु लोकप्रसिद्धं कारणत्वं वर्तते। कारणसम्बन्धिनोऽपि काणाः भवन्ति इति तस्य तात्पर्यं वर्तते। तत्र दर्शनप्रकर्षाश्रयः प्रत्ययः। अत्र यदुच्यते अंधानां कारणतमः इति कणिरयं सौक्ष्मे वर्तते। एवं अग्रे उच्यते अध्वर्यु वै श्रेयान् अन्येभ्यः प्रशस्येभ्यः। अध्वर्यः भवति अन्येभ्यः तत्र ऋत्विक्भ्यः
प्रशस्येभ्यः अत्र वर्तते, श्रेयान् वर्तते। एवं पापीयान् प्रतिस्थाता वा। तो एवं अग्रे उच्यते यत अदूर विप्रकर्ष इति वक्तव्यम्। अदूर विप्रकर्ष, अदूर विप्रकर्ष इत्यपि एकदेशिनः एव कथनं वर्तते। अत्र यथा पूर्वम् उक्तम् आसीत् यत् सर्वे इमे किंचित् पश्यन्ति अयम् येषां कारणतमः इति एतस्य तात्पर्यम् अत्र कथितम्। अर्थात् अत्र अल्पदर्शन प्रकर्षः अत्र भवति। अदर्शन प्रकर्ष इति पाठविषये। अदूर विप्रकर्ष इति वक्तव्ये किं भवति? तो अदूर विप्रकर्षे यदा एवं उच्यते तत्र भाष्यकारः कथयति अतएव उच्यते अदूर विप्रकर्षे यत् इह न भवेत् महान् सर्षपः महान् हिमवान् इति। तो अत्र तथा न भवति। तत्र अनुभूतत्वात् इह महाभूत महान् सर्षपः महान् हिमवान् इति। सर्षपान् महीयान् हिमवान् इति मा भूत् इति तात्पर्यम्। अग्रे तावत् उच्यते जातेर्नेति वक्तव्यम्। जातेर्न भवति। यमाभूत वृक्षोऽयं प्लक्षोऽयम् अत्र न भवति। न तदानीम् इदं भवति गोतरः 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 गोतरा। तो एवं अत्र विचारः जायते जातेर्न वक्तव्यं। जाते अपि कार्यं न भवति। यथा इयमाभूत् वृक्षोऽयं प्लक्षोऽयम् अत्र भवति। न हि तर्हि इदानीम् इदं भवति। तर्हि अत्र उच्यते न तर्हि इदानीम् इदं भवति गोतरः गोतरा अश्वतरः अश्वतरा। अत्र कथं स्यात्? अत्र तरप् प्रत्ययः इति विषये प्रश्नः उच्यते। नैव स जातेः प्रकर्षः। जातेः प्रकर्षः नास्ति। कस्य तर्हि गुणस्य प्रकर्षः वर्तते। गौरयं यः शकटं भवति सः शकटः गौरतरः इति प्रसिद्धे वर्तते। अतएव अत्र उच्यते कस्य तर्हि प्रकर्षः गुणस्य। गौरं यः शकटं वहति गोतरोऽयं शकटं वहति धीरञ्च। एवं अत्र प्रतिपादितं गौरियं या समां समां विजायते गोतरा इयं या समां समां विजायते श्रीवत्सा इति। एतार्यम् अत्र भाष्ये। तो इत्थम् अत्र विचारः प्रवर्तितः। अग्रे तावत् उच्यते अश्वोऽयं यः 4 योजनानि गच्छति अश्वतरोऽयं यः 8 योजनानि गच्छति। अर्थात अत्र अयम् अश्वः यः 4 योजनानि गच्छति अयम् अश्वतरः 8 योजनानि गच्छति समाने एव काले। तो एवं अग्रे तावत् विचारः प्रवर्तते यत् अश्वः 8 योजनानि गच्छति गावः 4 योजनानि गच्छति। अश्वोऽयं 4 योजनानि गच्छति अश्वतरः अयम् अश्वतरः यः 8 योजनानि गच्छति। तो अग्रे तावत् उच्यते यदप्युच्यते क्रियमाणे चापि गुणग्रहणे समान गुणग्रहणं कर्तव्यम्। एते सर्वे विचाराः तत्र एकदेशीदृष्ट्या अत्र विधीयन्ते। क्रियमाणे चापि गुणग्रहणे समान गुणग्रहणं कर्तव्यम्।
शुक्लात् कृष्णे न भवेत् अर्थात यत्र शुक्ल गुणः एव वर्तते तत्र तत्रैव प्रकर्षः अत्र गृहीतः स्यात् कृष्णे प्रकर्षः गृहीतः न स्यात् एतदर्थमत्र कर्तव्यम्। भाष्यकारः कथयति न कर्तव्यम्। कथमिति तो या स्पर्धा भवति स समान गुणे एव भवति, समान गुणे एव स्पर्धा भवति, नहि आढ्याभिरूपौ स्पर्धेते। अत्र स्पर्धा हेतोः गुणस्य शब्देन अनाश्रयणात् शब्दाश्रित स्पर्धा हेतु यदा प्रकर्षः तदा अत्र भवति। तो अत्र न च शुक्लात् न हि आढ्याभिरूपौ स्पर्धेते, तो वाचकत्वेन खल्वपि उत्पत्तव्यम्। तात्पर्यम् इत्थं वर्तते एतस्य भाष्यग्रन्थस्य यत् समानाः गुणाः यत्र भवन्ति तद्विषये एव स्पर्धा भवति। यथा कश्चन अत्र तीव्रं धावति, तो ये तीव्रं धावन्ति तेषु विषये एव स्पर्धा भविष्यति। या मन्दं धावति कश्चन तीव्रं धावति तयोः विषये स्पर्धा न भवितुमर्हति। तो एवं समान गुणे स्पर्धा भवति, न हि आढ्याभिरूपौ स्पर्धेते। आढ्याभिरूपणां स्पर्धा हेतु गुण शब्देन अनाश्रयणात् शब्दाश्रित स्पर्धा हेतु प्रकर्षेतु भवत्येव प्रत्ययः। आढ्याभिरूपः आढ्याभिरूपयोः आढ्याश्रेयान् शुक्ल कृष्णयोरपि तदा भवति प्रत्ययः। अतएव अत्र पुनः अपि कथयति। अत्र किं कथयति अत्र शुक्ल कृष्णयोरपि तदा भवति प्रत्ययः उज्ज्वलतरोऽयं कृष्णात् शुक्लः इति एव रूपेण। यदुच्यते न च शुक्लात् कृष्णे प्रत्ययः उत्पद्यमानः वाचकः स्यात् इति विषये अत्र कैयटः लिखति शुक्ल कृष्ण शुक्लतरः इत्युक्ते शब्द प्रवृत्ति निमित्त प्रत्ययासन्न शुक्ल गुणान्तरापेक्षः प्रकर्षः अत्र उल्लिखितः वर्तते। शुक्ल गुण निमित्त द्रव्य प्रकर्षावगमात् इत्यत्र प्रतिपादितम्। इत्थम् अत्र भूयान् विचारः वर्तते। समयाभावात् अत्र विरम्यते। आगामिनि दिने पुनः एतस्मिन्नेव सूत्रे विचारः भविष्यति। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।